नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया प्रोक्तं यत् शिक्षा सशक्तीकरणस्य महत्वपूर्णं साधनं विद्यते। शिक्षा एव जनान् आत्मनिर्भरं जागरूकः सक्षमश्च कारयति। ह्यः नवदिल्ल्याम् असौ जनजातीय छात्रवृत्ति लाभार्थिनः सम्बोधयति स्म। अस्मिन् अवसरे सा प्रोक्तवती यत् वास्तविक विकासः तदैव सम्यक् रूपेण प्राप्स्यते यदा समाजस्य सर्वे एव पक्षाः सामाजिकेन आर्थिकेन शैक्षणिकेन च रूपेण विकसिता भविष्यन्ति। सा रेखांकितवती यत् सर्वकारस्य छात्रवृत्ति योजनाया जनजातिवर्गेभ्यः उच्चशिक्षायाः अवसराणां च प्रदानेन तेषां जीवनं परिवर्तितं। द्रौपदी मुर्मू वर्यया अकथयत् यत् भारते प्रतिभासम्पन्नानां नैयून्यं न अस्ति, अपितु तेषाम् अभिज्ञानं पोषणं तेभ्यः उचितमार्गदर्शनप्रदानं च आवश्यकम् अस्ति। यूनिफाइड पेमेंट्स इंटरफेस यूपीआई इत्यनेन विगतमासे 23.20 अर्बुदरूप्यकाणाम् आदानप्रदान विषयकं शिखरं समाप्तवम्। वित्तीय सेवा विभागः सार्वजनिक संदेशमाध्यमे लिखिते संदेशे डिजिटल इति रूपेण धनदानप्रदानं स्वीकर्तुं नागरिकान् प्रति आभारं व्यक्तीकृतवान्। केंद्र सर्वकारेण आव्रजनियमे विदेशनियमेषु च संशोधनम् अधिसूचितम् अस्ति। नियमानुसारं भारते 80+ दिनानि यावत् आगम्यमानाः वैदेशिकाः यदि स्वकीयं प्रवाससमयं वर्धयितुम् इच्छन्ति तर्हि तेभ्यः आव्रजनावधेः समाप्तिपूर्वम् एव पञ्जीकरणम् अनिवार्यम् अस्ति। इतः पूर्वम् 80+ दिनानाम् अवधेः समाप्त्यनन्तरं 14 दिनाभ्यन्तरं पञ्जीकरणम् आवश्यकम् आसीत्। भारतस्य मुख्यन्यायाधीशः न्यायमूर्तिः सूर्यकान्तः इत्यसौ ह्यः सर्वोच्चन्यायालयस्य 5 न्यायाधीशेभ्यः पदस्य शपथवचनं प्रायच्छत्। विज्ञान प्रौद्योगिकी मंत्री डॉक्टर जितेन्द्र सिंहः जर्मनी देशस्य थरिंगिया इत्यस्य मंत्री राष्ट्रपतिः मारिया वोग्ट् इत्यसौ च ह्यः नवदिल्ल्यां क्वांटम संचारस्य फोटोनिक्स इत्यस्य उद्योगनेतृत्वभूतस्य डीप टेक सहयोगस्य च विषये चर्चितवन्तौ। अस्मिन् अवसरे भाषमाणः डॉक्टर सिंहवर्यः अकथयत् यत् अद्य देशः विश्वस्य तृतीयस्य सर्वोच्च स्टार्टअप इकोसिस्टम इत्यस्य अध्यक्षतां करोति, अपि च जैव प्रौद्योगिकी, स्वास्थ्य सेवा, जल प्रौद्योगिकी, कृत्रिम बुद्धिमत्ता, अंतरिक्ष प्रौद्योगिकी चेत्यादिषु क्षेत्रेषु अंतर्राष्ट्रीय सहयोगस्य महत्वपूर्णावसरान् प्रयच्छति। राष्ट्रीय पंचायत पुरस्कारः समारोहः अद्य नवदिल्ल्याम् आयोजयिष्यते। एते पुरस्काराः देशस्य 240 संख्याकेभ्यः उत्कृष्ट पंचायतेभ्यः प्रदास्यन्ते। समारोहावधौ दीनदयाल उपाध्याय पंचायत सतत विकास पुरस्कारः इत्यस्यां श्रेण्यां 34 ग्राम पंचायतेभ्यः, नानाजी देशमुख सर्वोत्तम पंचायत सतत विकास पुरस्कार श्रेण्यां च 8 पंचायतेभ्यः पुरस्काराः प्रदास्यन्ते। प्राप्त पुरस्काराः पंचायत प्रमुखाः स्वकीयाः सर्वोत्तमा कार्यप्रणालीः उपलब्धीन् चाधिकृत्य प्रस्तुतिं दास्यन्ति। भारतीय ऋतुविज्ञान विभागः इत्यनेन राजस्थान, गुजरात, पश्चिम मध्यप्रदेश, ओडिशा, आन्ध्रप्रदेशस्य तटवर्ती क्षेत्रेषु दिनसमये गर्जनेन विद्युत् तरंग चमत्कृत्येन च सह झञ्झावातस्य सञ्चेतना प्रवर्तिता अस्ति। कर्नाटकस्य अन्तरिक्षक्षेत्राणि केरलं, माहे, लक्षद्वीप, तमिलनाडु,
पुदुचेरी कराईकल चेत्यादिषु क्षेत्रेषु अद्य तीव्रवृष्टिः भविष्यति। आगामिषु दिवसत्रयेषु हरियाणा, चंडीगढ़, दिल्ली, छत्तीसगढ़, झारखंड, गुजरात, गोवा, महाराष्ट्र, आंध्र प्रदेश, तेलंगाना, पश्चिम उत्तर प्रदेश प्रभृतिषु क्षेत्रेषु तीव्रझञ्झावातेन सह गर्जनस्य विद्युत्तरङ्गचमत्कृतस्य च संभावना वर्तते। तमिलनाडु केरल राज्ययोः अगस्त्य मलाई पारिस्थितिक परिदृश्यम् इत्यस्य संरक्षित क्षेत्रेषु अतिक्रमणम् अधिकृत्य गंभीर संज्ञानम् अंगीकुर्वन् सर्वोच्च न्यायालयः एकां समयबद्ध अतिक्रमणमुक्ति योजना निर्मातुं तां प्राथमिक आधाररूपेण प्रतिष्ठापयितुं च निर्देशं प्रायच्छत् इति वार्ताः। धन्यवादाः।